गच्छति न क्षणमपि चा तु तिष्ठत्य कर्म कृत् पार्यते हवश कर्म सर्वैर्गुणैः कर्मेन्द्रियाणि संयम्यय आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते यस्विन्द्रियाणि मनसा नियम्या त्वं कर्म ज्यायोज कर्मणः शरीरयात्रापि च ते तत्र सिद्ध्येत कर्मणः यज्ञाथात् कर्मणोऽन्यत्र लोकोऽयं कर्मकन्दनः तदर्थं कर्म कौन्तेयं मुक्तसङ्गः समाचर स यज्ञा प्रजापतिः अनेन प्रसविष्यत्वमेषवो स्पृष्टकामदुःख देवान् भावयतानेन ते देवा भावयन्तु वः परस्परम् भावयन्तः श्रेयः परम् इष्टान् भोगान् हि वो देवादास्यन्ते यज्ञ शिष्टाशिनः सन्तो उचितं ते सर्वषयीणि पदम् पापाये पचन्त्यात्मकारणात् अन्धाद् भवन्ति भूतानि पर्जन्यादन्धसम्भवः यज्ञाद् भवति पर्जन्यो यज्ञः भवम् तस्मात् सर्वगतं प्रतिष्ठितम् एवं प्रवर्तितये चक्रन्वर्तयति वयः अभायुरिन्द्रिया रामो भोगं पात स जीवति यस्वात्मरतिरेव मानवः आत्मन्येव च सन्तुष्टस्तस्य का उपनिषत्सु प्रथमविद्याया